नमस्कार नमका संबंधी ऐदो भाग प्रारंभ ओं नमो भवाज च रुद्राज च नम शर्वाज च पशुपत च ओं नमो भवाज च रुद्राज च नम शर्वाज च पशुपत च नम शर्वाज च पशुपत च नम शर्वाज च पशुपत च ओं नमो भवाज च रुद्राज च नमो भवाज च रुद्राज च नम शर्वाज च पशुपत च नम शर्वाज च पशुपत च नमो नीलग्रीवाय च नमो नीलग्रीवाय च शितिकंठाय च नमो नीलग्रीवाय च शितिकंठाय च नमः कपर्दिने च नमः कपर्दिने च व्युप्तकेशाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमः सहस्राक्षाय च शतधन्वने च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशाय च नमो गिरीशाय च शिपिभिष्ठाय च नमो गिरीशाय च शिपिभिष्ठाय च नमो गिरीशाय च शिपिभिष्ठाय च नमो मेढुष्ठमाय नमो मेढुष्ठमाय च सुमते च नमो मेढुष्ठमाय च सुमते च नमो ह्रस्वाय च वामनाय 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 च नमो बृहते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो वृद्धाय च संवृद्धने च नमो वृद्धाय च संवृद्धने च ओं नमो भवाय च रुद्राय च नमो भवाज च रुद्राज च नम शर्वाज च पशुपत च नम शर्वाज च पशुपत च नमो नीलग्रीवाय च शितिकंठाय च नमो नीलग्रीवाय च शितिकंठाय च नम कपर्दिने च नमो नीलग्रीवाय च शितिकंठाय च नम कपर्दिने च व्युप्तकेशाय च नम कपर्दिने च व्युप्तकेशाय च नम सहस्राक्षाय च शतधन्वने च नम सहस्राक्षाय च शतधन्वने च नम सहस्राक्षाय च शतधन्वने च नमो गिरीशाय च नमो सहस्राक्षाय च शतधन्वने च नमो गिरीशाय च शिपिभिष्ठाय च नमो गिरीशाय च शिपिभिष्ठाय च नमो मेढुष्ठमाय च सुमते च नमो मेढुष्ठमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो ह्रस्वाय च वामनाय च नमो ह्रस्वाय च वामनाय च नमो बृहस्पत नमो ह्रस्वाय च वामनाय च नमो बृहते च नमो बृहते च वर्षीयसे च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो वृद्धाय च संवृद्धने च ओं नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो भवाय च रुद्राय च नमः शर्वाय च पशुपत च नमो भवाय च रुद्राय च नमः शर्वाय च पशुपत च नमो नीलग्रीवाय च शितिकंठाय च नमो नीलग्रीवाय च शितिकंठाय च नमो नीलग्रीवाय च शितिकंठाय च नमः कपर्दिने च नमः कपर्दिने च व्युप्तकेशाय च नमः कपर्दिने च व्युप्तकेशाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च नमः सहस्राक्षाय च शतधन्वने च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशाय च शिपिभिष्ठाय च नमो गिरीशाय च शिपिभिष्ठाय च नमो गिरीशाय च शिपिभिष्ठाय च नमो मेढुष्ठमाय च सुमते च नमो मेढुष्ठमाय च सुमते च नमो नमो मेढुष्ठमाय च सुमते च नमो ह्रस्वाय च नमो ह्रस्वाय च वामनाय च नमो ह्रस्वाय च वामनाय च नमो नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो बृहते च वर्षीयसे च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो वृद्धाय च संवृद्धने च ओं नमो भवाय च नमो भवाज च रुद्राज च नमो भवाज च रुद्राज च नमः शर्वाज च पशुपतये च
नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो भवाय च रुद्राय च नमः शर्वा नमो भवाय च नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय शशिकण्ठाय च नमो नीलग्रीवाय शशिकण्ठाय च नमो नीलग्रीवाय शशिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः कपर्दिने च व्युक्तकेशाय च नमः कपर्दिने च व्युक्तकेशाय च नमो गिरिशाय च नमः कपर्दिने च व्युक्तकेशाय च नमो गिरिशाय च शिपिविष्ठाय च नमो गिरिशाय च शिपिविष्ठाय च नमो मेढुष्ठमाय च सुमते च नमो मेढुष्ठमाय ते सुमते च नमो ह्रस्वाय च वामनाय च नमो ह्रस्वाय च वामनाय च नमो ह्रस्वाय च वामनाय च नमो बृहते च नमो बृहते च वर्षीयसे च नमो बृहते च वर्षीयसे च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो वृद्धाय च संवृद्धने च नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च नमो नीलग्रीवाय च शितिकण्ठाय च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो गिरिशाय च शिपिविष्ठाय च नमो गिरिशाय च शिपिविष्ठाय च नमो मेढुष्ठमाय च सुमते च नमो मेढुष्ठमाय च सुमते च नमो मेढुष्ठमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो ह्रस्वाय च वामनाय च नमो बृहते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमो अग्र्याय च प्रथमाय च नमो अग्र्याय च प्रथमाय च नमः आसवे च अधिराय च ॐ नमो अग्र्याय च प्रथमाय च नमो अग्र्याय च प्रथमाय च नमः आसवे च अधिराय च नमः आसवे च अधिराय च नमः आसवे च अधिराय च नमः शीघ्रयाय च नमः शीघ्रयाय च शीभ्याय च नमः शीघ्रयाय च शीभ्याय च ॐ नमः शीघ्रयाय च शीभ्याय च नमः ऊर्म्याय च नमो ऊर्म्याय च वस्वन्याय च नमो ऊर्म्याय च वस्वन्याय च नमो ऊर्म्याय च वस्वन्याय च वस्वन्याय च नमस्रो नमो ऊर्म्याय च वस्वन्याय च नमस्रो तस्याय च दीप्याय च नमस्रो तस्याय च दीप्याय च नमो अग्र्याय च प्रथमाय च नमो अग्र्याय च प्रथमाय च नमः आसवे च अधिराय च नमः आसवे च अधिराय च नमः आसवे च अधिराय च नमः शीघ्रयाय च शीभ्याय च नमः शीघ्रयाय च शीभ्याय च नमः ऊर्म्याय च ऊर्म्याय च वस्वन्याय च नमः ऊर्म्याय च वस्वन्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमः स्रोतस्याय च दीप्याय च नमः स्रोतस्याय च दीप्याय च नमो अग्र्याय च प्रथमाय च नमो अग्र्याय च प्रथमाय च नमः आसवे च अधिराय च नमः आसवे च अधिराय च नमः शीघ्रयाय च शीभ्याय च नमः शीघ्रयाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रो नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च नमः स्रोतस्याय च दीप्याय च नमः स्रोतस्याय च दीप्याय च ॐ नमो अग्र्याय च प्रथमाय च नमः आसवे च अधिराय च नमः शीघ्रयाय च शीभ्याय च ॐ नमो अग्र्याय च प्रथमाय च नमः आसवे च नमो अग्र्याय च प्रथमाय च नमः आसवे च अधिराय च नमः शीघ्रयाय च शीभ्याय च नमः शीघ्रयाय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च
नम ऊर्म्याज वस्वन्याज च नम श्रोतस्याज च दीप्याज च नम श्रोतस्याज च दीप्याज च ओम नमो अग्र्याय च प्रथमाज च नमो अग्र्याय च प्रथमाज च नम आसवे च जराज च नम आसवे च जराज च नम शीघ्रियाज च शीभ्याज च नम शीघ्रियाज च शीभ्याज च नम शीघ्रियाय च शीभ्याज च नम नम शीघ्रियाय च शीभ्याय च नम ऊर्म्याज च नम ऊर्म्याय च वस्वन्याज च नम ऊर्म्याय च वस्वन्याज च नम श्रोतस्याज च दीप्याज च नम श्रोतस्याज च दीप्याज च ओम नमो अग्र्याय च प्रथमाज च नम आसवे च नमो अग्र्याय च प्रथमाज च नम आसवे च जराज च नम आसवे च जराज च नम शीघ्रियाय च शी नम शीघ्रियाज च शीभ्याज च नम शीघ्रियाय च शीभ्याज च नम शीघ्रियाय च शीभ्याज च नम ऊर्म्याज च वस्वन्याज नम ऊर्म्याज च वस्वन्याज च नम श्रो नम ऊर्म्याज च वस्वन्याज च नम श्रोतस्याज च दीप्याज च नम श्रोतस्याज च दीप्याज च नमो अग्र्याय च प्रथमाज च नमो अग्र्याय च प्रथमाज च नम नम आशिषे नम नम नमो अग्र्याय च प्रथमाज च नमो अग्र्याय च प्रथमाज च नम आशवे च जराज च नम आशवे च जराज च नम शीघ्रियाज च नम शीघ्रियाय च शीभ्याज च नम शीघ्रियाय च शीभ्याज च नम नम शीघ्रियाय च शीभ्याय च नम ऊर्म्याज च वस्वन्याज च नम ऊर्म्याज च वस्वन्याज च नम श्रोतस्याज च दीप्याज च नम श्रोतस्याज च दीप्याज च नमो अग्र्याय च प्रथमाज च नमो अग्र्याय च प्रथमाज च नम आ नम आशवे नम आशवे च जराज च नम आशवे च जराज च नमो अग्र्याय च प्रथमाज च नम आशवे च जराज च नमो अग्र्याय च प्रथमाज च नम आशवे च जराज च नम शीघ्रियाय च शीभ्याज च नम शीघ्रियाज च शीभ्याज च नम ऊर्म्याय च वस्वन्याज च नम ऊर्म्याज च वस्वन्याज च नम श्रोतस्याज च दीप्याज च नम श्रोतस्याज च दीप्याज च नम श्रोतस्याज च दीप्याज च नमो अग्र्याय च प्रथमाज च नम आसवे च जराज च नमो अग्र्याय च प्रथमाज च नम आसवे च जराज च नम आसवे च जराज च नम शीघ्रियाज च शीभ्याज च नम शीघ्रियाज च शीभ्याज च नम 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 शीघ्रियाय च शीभ्याज च नम ऊर्म्याज च वस्वन्याज च नम ऊर्म्याज च वस्वन्याज च नम श्रोतस्याज च दीप्याज च नमो अग्र्याय च प्रथमाज च नम आसवे च नम अग्र्याय च प्रथमाज च नम आसवे च नम आसवे च जराज च नम आसवे च जराज च नम आसवे च जराज च नम शीघ्रियाज च शीभ्याज च नम शीघ्रियाज च शीभ्याज च नम ऊर्म्याज च नम ऊर्म्याज च वस्वन्याज च नम ऊर्म्याज च नम ऊर्म्याज च वस्वन्याज च नम श्रोतस्याज च दीप्याज च नमो अग्र्याय च प्रथमाज च नमो अग्र्याय च प्रथमाज च नम आसवे च नम आसवे च जराज च नम आसवे च जराज च नम शीघ्रियाज च शीभ्याज च नम शीघ्रियाय च शीभ्याज च नम ऊर्म्याज च वस्वन्याज च नम ऊर्म्याज च वस्वन्याज च नम श्रोतस्याज च नम श्रोतस्याज च दीप्याज च।